पाहि यज्ञपतिं यज्ञपतिं पाहि मां पाहि यज्ञपतिं यज्ञपतिं पाहि मां यज्ञपतिमिति यज्ञपतिं पाहि मां पाहि मां यज्ञन्यै यज्ञं मां पाहि मां यज्ञन्यं यज्ञन्यै यज्ञं मां यज्ञन्यं यज्ञन्यमिति यज्ञन्यं सदन्घृतस्य यो नौता विष्णो पाहि पाहि यज्ञं पाहि यज्ञपातिं पाहि मां यज्ञन्यं सर्वेभ्यो वै सर्वेभ्यो वै कामेभ्यः कामेभ्यो वै सर्वेभ्यो वै कामेभ्यः वै कामेभ्यः कामेभ्यो वै कामेभ्यः सन्धिः कामेभ्यो वै कामेभ्यः सन्धिः कामेभ्यः सन्धिः कामेभ्यः सन्धिर्दुहे सन्धिः कामेभ्यः सन्धिर्दुहे सन्धिर्दुहे तत्तद्दुहे सन्धिर्दुहे तत् सन्धिरिति सन्धिः दुहे तत्तद्दुहे तद्यजमानास्तद्दुहे तद्यजमानास्तद्यजमानास्तद्यजमानाः सर्वान् यजमानास्तद्यजमानाः सर्वान् यजमानाः सर्वान् यजमानाः सर्वान् कामान् सर्वान् यजमानाः सर्वान् कामान् सर्वान् कामान् सर्वान् कामान् रुन्धते इति रुन्धते शतायुस्वाहेत्याः शतायुर्वै पुरुषः शतवीर्यः आयुरेव वीर्यमवरुन्धे सहस्राय स्वाहेत्याः आयुर्वै सहस्रम् आयुरेवावरुन्धे सर्वस्मै स्वाहेत्याः अपरिमितमेवावरुन्धे
அது வந்து இது தனியா வேற யாரோ கோவில புக்கு சொல்லிருக்காங்க நீங்க இந்த பக்கம்